अयम् पन्थानो वित्तः पुराणो यतो देवा उदजायन्त विश्वे अतश्चिता जनिषेष्टप्रवृद्धो मातरममुजापत्तवेगः नाहमतो निराजा दुर्गहैतत्तीरश्च नाः पार्श्वान्निर्गमाणि बहूनि मे अकृताकत्वानि युद्धैत्वेन सन्त्वेन पृच्छै राजतीम् मातरमन्वचष्टननानुगान्यनुगमानि तष्टुर्गृहे अबिभत्सो ममिन्द्रस्वतधन्यम् शम्भोः सुतस्य किम् शरदः कृणभद्यम् सहस्रम् मासो जभार शरदश्च पूर्वीः नहीन्वस्य प्रतिमानमस्य नतर्जातेषु तये जनित्वाः अवद्यमेव मन्यमाना गुहाः करिन्द्रम् माता वीर्येणान्वेष्टम् अथोदस्तात् सुजवत्कम्बसा न आरोदसी अपृणाज्जायमानः एता हर्षम् जललाभवन्तीर्विरावरीरिव सङ्क्रोशमानाः एता विवृच्छमिदम् भनन्ति कमापो अद्रिम् परिधिम् रुजन्ति किमुष्वितस्मै निबिता भनन्तेन्द्रस्य पद्यन्ति दिशम् तापाः ममैतान् पुत्रो महतावधेन वृत्रम् जघन्वा असृजद्विसिन्धून् ममच्छनत्वा युवतिः परा सममच्छनत्वा कुशवा जभार ममच्चिता पश्युषमे ममृढ्यर्ममच्चितिन्द्रः सहसोदधिष्ठत् ममच्चलते मघपन्यम् सोनिविद्वाङ्गपहनो जघान उत्तरो बभूवाञ्छिरो दासस्य सम्पीनग्वधेन दृष्टिः स सुभश्च वीरम् दभागमनाधृष्यम् ऋषभम् तुम् रवीन्द्रम् अरीळम् वत्सम् चरथाय माता स्वयम् गातुम् तन्वगिच्छमानम् उत माता महिषमन्ववेन दधीत्वा जगति पुत्रदेवाः अथा ब्रवीद्वृत्रमिन्द्रो हनिष्यम् सखे विष्णोवितरम् विक्रमस्व कस्ते मातरम् विधवामचक्रशृङ्गस्त्वामजिघाम् सच्चरन्तम् कस्ते देवो अधीवाद्दीगासीद्यप्राक्षीणाः पितरम् पादगृह्य अवर्त्यासु न आन्त्राणि पेचेन देवेषु विविधे मर्धितारम् अपश्यम् जायामहीयमानामधामेश्येनो मध्वाजभार एव भद्रन्नो अपि वातयमनाः हरिः एवात्मामिन्द्रवज्रन्नत्र विश्वे देवासः सुभवासभूमाः महामुभे रोदसी वृद्धमृष्णम् निरेकमिद्वृणते वृत्रहत्ये अवासृजन्त जिव्रयो न देवा भुवः सम्रालिन्द्रसत्ययोनिः अहन्नहिम् परिसया नवन्न प्रवर्तनीररतो विश्वधेनाः अदृक्नवन्तम् विजतमबुद्ध्यमबुध्यमानम् सुषुपानमिन्द्र सप्त प्रतिप्रपद आसया नमहिम् वज्रेण विरीना अपर्वन् अक्षोदयच्छव साक्षामबुद्ध्यम् वार्णवदस्तवीषेभिरिन्द्राः दृढान्यौघ्नादु समानवोजो वाभिनत्ककुभः पर्वतानाम् अभिप्रदर्दुर्जनयो न गर्भम् रसाजिव प्रजायुः साकमद्रजः अदर्पयो विसृतभुजपूर्णेन् त्वम् वृताम् हरिणा इन्द्रसिन्धून् त्वम् महीमवनिम् विश्वधेनाम् दुर्वीता ये वैयायक्षरन्ति
अरमयो नमसै जगन्नः सुतरणाम् अगृणोरिन्द्रसिन्धून् प्राग्रवो न भन्वो ओ न भग्वाद्भस्राविन्वद्युपदेर्गज्ञाः धन्वान्यज्राङ्गमृणत्रिषाणाम् अधोगिन्द्रस्तर्यो ओदम् सुपत्नीः पूर्वे ऋषसः सरदश्च गोत्ता वृत्रम् जघन्वाम् असृजद्विसिन्धून् परिष्ठिता अतृणद्बद्बधानाः श्रीराजिन्द्रस्रवीतवे पृथिव्या अम्रेभिः पुत्रमग्रवो अधानम् निवेशनाद्धरिभाजभर्थ या अन्धो अख्यदहि मादधानो निर्भूजुखच्चित्समरम् तपर्व प्रते पूर्वाणि करणानि विप्रा विद्वांः विदुषेकरांसि यथा यथा वृष्ण्याः निःस्वगोत्तापांसि राजन्नर्या विवेशीः नोष्टुतयम् रणुगृणानयिषम् चरित्रे नद्यो ओनवीवेः अकालिदे हरिभो ब्रह्मणव्यम् धिया स्याः मरथ्यः सदासाः आन इन्द्रो दूरादान आसादभिष्टिकृतमसेयासदुग्रः गोजिष्ठेभिर्नृपतिर्वज्रबाहुः सङ्गे समत्सु दुर्वणिः प्रतन्यून् आन इन्द्रो हरिभिर्जात्वत्सार्वाचीनो वसे राधसे च तिष्ठादिवज्रीमघवाभिरप्सीमम् यज्ञमनूनो वाजसातौ इमम् यज्ञम् त्वमस्माकमिन्द्रपुरोदधत्स निष्यसि कृतम् नः स्वग्नीव वज्रेन् सनयेधनानाम् त्वया वयमर्य आयुञ्जयेम उषन्नुषणः सुमनावुपाके सोमस्य न सुषूतस्य स्वधावः वायुन्द्रप्रतिभृतस्य मध्वस्य मन्दसाममदः पृष्ट्येन ऋषिभिर्नवेभिर्वृक्षो न भक्वशृण्यो न येताः मर्यो न योषामभिमन्यमानोच्छाः विवग्निपुरुहोतमिन्द्रम् गिरिर्नयसुरवान्द्रः सना देवसः से जातमुग्रः आदर्दावज्राम् स्थवीरम् न भीमपुत्रे वको संवसूनाम् दृष्टम् यस्य वर्ता जनुषान्वस्ति न राधसामरीतामघस्य उद्वारुषानस्तविषेव उग्रास्मभ्यम् दद्धि पुरुहूतराजः ईक्षे राजः क्षयस्य दर्शनीनामुतमृजनामवर्तासि गोनाम् शिक्षानरः समिधेषु प्रहावान् वस्वो राशिमभिनेतासि भूरिम् तच्छृण्वे सच्चासजुष्टो जयाः गृणोति मुहुकाति दृश्वः गुरुदासुषे विचयिष्टो अम्भोधाः दधाति द्रवीणम् चरित्रे मानो मर्धीराभरादद्धितन्नः प्रदासुषे दातवे भूरि यत्ते नव्ये देष्णे स्वस्ते अस्मिन्तभुक्थे प्रभ्रवाम वयमिन्द्रस्तुवन्ताः नोष्टुतयिन्द्रनो गृणानयिषम् चरित्रे नद्यो ओनपीपेः अकालिते हरिवो ब्रह्मणव्यम् धिया स्याः मरथ्यः सदासाः आयात्येन्द्रो वसमुपनयिः स्तुतस्य धमादस्तु सूराः वावृधानस्तवीशीर्यस्य पूर्वीर्यो नक्षत्रमभिभूतिपुष्यात् तस्य दिहस्तवधवृष्ण्यानि तु विद्युम्नस्य विराधसोनृन् यस्य क्रतुर्विदध्यो सम्राट्साह्वान्तरुद्रो अभ्यस्ति कृष्टीः आयात्विन्द्रो दिवा पृथिव्या मक्षुसमुद्रादुतभापुरीषात्
स्वर्णराजवासेनो मरुत्वान् परावतोः वासदानाधृतस्य सूरस्य राजो बृहतो ययीसेतमुष्टवामविदथेष्विन्द्रम् यो वायुना जयति गोमादेषु प्रधृष्णुजानयति वस्यो अच्छ उपयो नमो नमसिस्तभाजन्नियत्ति वाजम् जनजन्निदध्यै किञ्जदानः पूर्वमाराभुक्थैरेन्द्रम् कृण्वेद सदानेषु होताः धिषा यदि धिषण्यन्तः सरण्यान् सदनम् को अद्रीमौसिजस्य गोहे आदुरोषाः पास्त्यस्य होतायो नो महान् संवरणेषु वह्निः सत्रायतीम् भार्भरस्य वृष्णस्य शक्तिदुष्मस्तु पते भराय गुहायतीमौसिजस्य गोहे प्रयद्धिये प्राजसेमदाय वियद्वरांसि पर्वतस्य वृन्दे वयोभिर्जिन्वे अपाम् जवांसि वियद्गौरस्य गभयस्य गोहे यदीवाजाय शुद्ध्यो वहन्ति भद्राते हस्ता सुकृतोदपानी प्रयन्तारास्तु पते राध इन्द्र कादे निषत्तिमुनो मत्सिकिन्नो दूजुहर्षसेदा तवावु एवावस्व इन्द्रः सत्यः सम्राड्ढन्ता भृत्रम् वरीवः पूरवेकः पुरुष्टुतः क्रत्वा नः सग्धिराजो भक्षीयते वसो दैव्यस्य नोष्टुत इन्द्रनो गृणानयिषम् चरित्रे नद्यो ओनपीपेः अपरारिते हरिवो ब्रह्मणव्यम् धियास्याः मरथ्यः सदासाः यन्न इन्द्रो जुजुषे यच्चवष्टितन्नो महान् कारति सुष्म्याचीत् ब्रह्मस्तोमम् मघवासोममुक्तायो अस्मानम् समसा बिभ्रतेति वृषावृषम् धिम् चतुरश्रिमस्यम् उग्रो बाहुभ्याम् नृतमस्सजीवान् श्रिये परुष्णीमुषमानपूर्णाम् यस्याः पर्वाणि सख्याय विद्मे यो देवो देवतमो जायमानो महोवाजेभिर्महद्भिश्च सुष्मैः दधानो वज्रम् बाह्वो रुसन्तम् यामनेन रेजयत्प्रभूम विश्वारोधांसि प्रपतश्च पूर्वीर्यौर्विश्वाजनीमन् रेजदक्षाः आमादराभरति सुष्म्यागोर्नृवत्परिज्वन्नोऽनुबन्तवादाः साधूत इन्द्रमहतो महानि विश्वेष्वित्सवनेषु प्रवाच्याः यच्छूरधृष्णो धृषदाद दृष्ट्वा न हिंवज्रेण सपसा विवेशीः साधूते सत्यातो बिन्वम् न विश्वा प्रधेनवस्य स्रते वृष्णवूध्नाः अथाहद्रेणमनोऽभिजाना प्रसिन्ध भोजवसा चक्रमन्त अत्राह ते हरिवस्तावु देवीरवोभिरिन्द्रस्तवन्तः स्वसारः यच्छेमनो प्रमजो बद्बधाना दीर्घामनुप्रसीदम् चन्दयध्यैः पिपीले हंसर्मध्यो न सिन्धुरात्वासमीसमानस्य शक्तिः अस्मद्रक्षुसुजानस्य यम्या आसुन्नरस्मिन् दुव्योज संगोः अस्मे परिष्टाग्निः ज्येष्ठा गृह्णानि सत्रासहुरे सहांसि अस्मभ्यम् वृत्रा सुवनाः निरन्ति जहिमधर्वनुषो मर्त्यस्य अस्माकमित्सुर्नहि त्वमिन्द्रास्मभ्यम् चित्राम् उपमाहि वाजानि अस्मभ्यम् विश्वायुषनः पुरम् धीरस्माकम् सुमाघवन् बोधिगोदाः नोष्टुत इन्द्रनो गृणानयिषम् चरित्रे नद्यो ओनपीपेः अकारिते हरिवो ब्रह्मणव्यम् धियास्यामरथ्यः सदासाः
तथा महामृधक्कस्य होदर्यज्ञम् जुषाणो अभिसोममूधाः पिबन्नुसानो जुषमानो अन्धो ववक्षरिष्वस्सु जते धनाय को अस्य वीरस्य धमादमापसमानम् ससुमतिभिः को अस्य तदस्य चित्रम् चेकितेकदूती वृधे भूवच्छसमानस्य युज्योः कथा शृणोति हूयमानमिन्द्रः कथा शृण्वन्नवासामस्य वेद का अस्य भूर्वीरुपमातयोः कथैनमाहुः पपूरिम् चरित्रे कथा समाधश्च समानो अस्य न तदभिद्रवीणम् दीध्यानः देवो भूवन्नवेदामृतानाम् नमो जगृह्वा अभियज्जुजोषत् तथागतस्य उषसोऽव्यूष्टौ देवो मत्तस्य सख्यम् जुजोष तथागतस्य सख्यम् सखिभ्यो ये अस्मिन् कामम् सुयुजम् तदस्रे इमादमत्रम् सख्यम् सखिभ्यः कदानुजे भ्रात्रम् रब्रवाम श्रिये सुदृशो वपुरस्य सर्गास्वा अर्णचित्रतामविषागोः रुहम् सन्धरसामनीन्द्राम् वेदिक्ते दिग्मादुजसे अनीका ऋणादित्यत्र ऋणयान भुग्रो दूरे अज्ञाता उषसो बबाधे ऋणस्य हि सुहृदः सन्ति पूर्वेर्व्रतस्य धीतिर्वृजिनानि हन्ति ऋणस्य श्लोको बधिराजदर्दकर्णा बुधानः सुजमान आयोः ऋतस्य दृढाधरुणानि सन्ति पुरूणि चन्द्रावपूषे वपूंषि ऋतेन दीर्घमीषणन्तवृक्ष ऋतेन गाव ऋतमाविवेशुः ऋतन्ये मानऋतमिद्वनो त्रिदश्चतुष्पस्तु रजावो गव्योः ऋताय पृथ्वी बहुरे गभीरे ऋताय धेनोपरमे दुहाते नोष्टुत इन्द्रनो गृहानयिषम् चरित्रे नद्यो ओनपीपेः अकारिते हरिवो ब्रह्मणव्यम् धिया स्यामरथ्यः सदासाः कादुष्टुतिः सवसः सोनुमिन्द्रमर्वाचीनम् राधसाववर्तते यदिर्हि वीरो गृह्णते वसूनि सगोपतिर्निश्चिधाम् नो जनासः सवृत्रहत्येहव्यः स येभ्यः स सुष्टु स इन्द्रः सत्यराधाः स यामन्नामघवामत्याय ब्रह्मण्यते सुष्वये वरीबोधात् तमिन्नरो विह्वयम् ते समीकेरिक्वाम् सस्तन्वः कृण्वतत्राम् विशो यत्यागमुभयासो अग्मन्नरस्तोकस्य तनयस्य सातौ क्रतूयम् दीक्षितयो योगमुद्रासुषानासो विशो अन्नसातौ संयद्विशो ववृत्रन्तयुध्मा आदिन्नेम इन्द्रयन्ते अभीके आदिद्धनेम इन्द्रियम् यजन्त आदित्पत्निः पूरोणासम् ऋच्चात् आदित्सोमो विपवृच्छाद सुष्वेनादिज्जुजोषवृषभम् यजध्यै क्रोच्यस्मै वरीभोजजित्थेन्द्राय सोममुसते शृणोति सद्धीनेन मनसा वीवेनन्त्वमित्सखायम् कृणुते समत्सु य इन्द्राय सुनवत्सोममद्यपदात्पत्तिरुतभृज्जातिधानाः प्रतीमनायो रुचथा निहर्यन्तस्मिन् दधगृहणम् सुष्ममिन्द्राः यदा स मर्यम् यचेदृघावादीर्घम् यदाजिमभ्यख्य दर्यः अधिक्रददृषणम् पत्न्यच्छादुरो नानिशीतम् सोमसुद्भिः भूयसा वस्वमचरत्कनीयो विक्रीतो अकानिषम् पुनर्यन् स भूयसा कनीयो नारीरे चेद्दीना दक्षाविदुहन्ति प्रवाणम्
इमम् दशभिर्ममेन्द्रम् क्रीणाति धेनुभिः यजा वृत्राणि जङ्घनदधैरम् मे पुनर्ददत् नो श्रुतयिन्द्रनो गृह्णानयिषम् चरित्रेण द्यो ओनपीपेः अकारिते हरिभो ब्रह्मणव्यम् धियास्याः मरच्छस्तदासाः अद्यनजो देवकाः मकुसन्निन्द्रश्च सख्यम् जुजोष ओ वा महेवसे पार्याय समिद्धे अग्नौ सुतसोमयीष्टे को नामवचसा सोम्याजमनाजुर्वा भवति वस्तपुस्राः कलिन्द्रस्य युज्जङ्गस्य हित्रम् गो भ्रात्रम् वष्टिकवलेकभूति को देवानामो अद्य वृणीते ज्योतिरीष्टे कस्याश्विनाविन्द्रो अग्निः सुतस्याम् सोः पीबन्ति मनसा विवेणम् तस्मा अग्निर्भारतः शर्मजम् सञ्जोक्मस्यात् सूर्यमुच्चरन्तम् इन्द्राय सुमभामेत्याहनरेणर्याय नृतमाय नृणाम् न तञ्जीरन्ति बहवो नभ्रावुर्वस्मादितिः शर्मजम् सत् प्रियः सुकृत्प्रिय इन्द्रे मनायः प्रियस्तु प्रावी प्रियो अस्य सोमी सुप्राव्यः प्राजुषारेण वीरः सुष्मे पत्नीम् कृणुते केवलेन्द्राः नाजुष्मेराभिर्न सखा न जामिर्जुष्प्राव्यो वहन्ते दवाचः न रेवदा पणिना सख्यमिन्द्रो सुन्वदासु सभाः सङ्गृणीते आस्य वेदखिलदिहन्ति नग्नम् विशुष्मजे भद्रजे केवलोऽभूत् इन्द्रम् परे वरे मध्यमास इन्द्रम् जान्तो वासिदास इन्द्रम् इन्द्रम् क्षियन्त बुधयुध्यमानानिन्द्रम् नरो वाजयन्तो हवन्ते अहम् मनोरभवम् सूर्यस्ताहम् कक्षीभाम् ऋषिरश्मिविप्राः अहम् कुत्समार्जुनेयम् प्रनिञ्जेऽहम् कविरुसनापस्य दामा अहम् भूमिमददामार्याजाहम् वृष्टिम् दासुषे मर्त्याय अहमोहनयम् वापसाना मम देवासो अनुकेतमायन् अहम् पुरो मन्दसारो वीरम् नवसाकम् नवतीः संवरस्य शततमम् वेश्यम् सर्वदा तादिवो दासमतिथिग्वम् यदावम् प्रसुषविभ्यो वरदो विरस्वप्रस्येनस्येनेभ्य आसुपत्वाः अचक्रयाय स्वधया सुपर्णो हव्यम् भरन्वनवे देवजुष्टम् भरद्यदि विरतो वेबीजानः पथोरुधामनोः जवा असर्जि तूयम् यजौ मधुना सोम्येनो तस्रवोः विविदेश्येनो अत्र जीवीश्येनो ददमानो अंसुम् परावतश्च गुणो मन्त्रम् मदम् सोमम् भरद्दादृहानो देवावान् दिवो अमुष्मादुत्तरादादाय आदायस्येनो अभरत् सोमम् सहस्रम् सवा अयुतम् च साकम् अत्रापुरम् धीरजहादराधीर्मदे सोमस्य मूरामूरः गर्भेण सन्नन्वेषामवेदमहम् देवानाम् जनीमानि विश्वाः शरम् मापुराजशीररक्षन्नधस्येनो जवसा निरदीयम् न घातमामभजोषम् च भाराभीमा सत्पक्षसा वीर्येण येर्मापुरम् धीरजहादरादीर्घमाताङ्गदरच्छोषुमानः अभयच्छेनो अस्मनीधद्योर्वियद्यदिवातभूः पुरम् धिम् सृजद्यदस्मा अवह क्षिपद्याम् कृशालुरस्तावनसा भुरण्यन्
निजिप्यजीमिन्द्रावतो न भुज्यम् श्येनो च भारबृहतो अधिष्णोः अन्तः पदत्पदत्यश्च पर्णमधयावानि प्रसीदस्य लद्वेः अधश्वेतम् कलसङ्गोभिरक्तमाविद्यानम् मघवाः शुक्रमन्धाः अधर्युभिः प्रजातम् मध्वो अग्रमिन्द्रो मदाय प्रतिधत्तिबध्यै सूरो मदाय प्रतिधत्तिबध्यै स्वायुगादभदत्सोपसख्येन्द्रो अपोमनवे सश्रुतस्कः अहन्न हि मरीणाः सप्तसिन्धूनपावृणोदपि हि देवखानि आयुधानि हीरत्सूर्यस्येन्द्रश्चक्रम् सहसा सद्य इन्दो अधिष्णुना बृहदा वर्तमानम् महोद्रुवो अपविश्वायुधानि अहन्निन्द्रो अदहदग्निरिन्दो पुरादस्योन्मध्यम् दीनादभीकेः दुर्गे दूरोणे कृत्वा न जाता पुरुसहस्रा सर्वाणि बर्हीत् विश्वस्मात् सीमधमान् इन्द्रदस्योन्विशोदासीरकृणोरप्रशस्ताः अबाधे धामप्रेणतम् निशत्रो न विन्दे धामपदितिम् वधत्वैः एवा सत्यम् मघवानायुवन्तरिन्द्रश्च सोमोर्वमश्यङ्गोः आदर्दृतमपि हि कान्यस्तारिहिजसुक्षाश्चित्तदृताना आनस्तुत उपवादेभिरुदीन्द्रजारिहरिभिर्मन्दसानः चिरश्चिदर्यस्वना पुरोन्यान् घोषेभिर्गृणानः सत्यराधाः आहिष्मायादिनर्यश्चिकित्वान् भूयमानः सोदृभिरुपयज्ञम् स्वस्वयो अभीरुर्मन्यमानस्वश्वानेभिर्मदति सम्भवीरैः श्रावयेतस्य कर्णाः वाजयज्ञैजुष्टामलप्रदिशम् मन्दयज्ञैः उद्वावृषानो राधसेतुविष्माङ्करम् न इन्द्रस्वतीर्थाभयम् च अच्छायोगन्तानाधमानभूती यथा विब्रह्मवमानम् गृणन्तम् उपपतनिधानो दुर्या आसून् सहस्राणि शतानि वज्रबाहुः बोधा सोमघवन्निन्द्रविप्राः वयम् ते श्यामसूरयो गृणन्तः भेदानासो बृहद्दीपस्य राजः कार्यस्य धावनेः पुरुक्षोः न कीरेन्द्रत्वदुत्तरो नज्रायाङ्गस्य वृत्रहन् न कीरेवायथात्वम् सङ्क्राते अनुपृष्टयो विश्वाः चक्रेवावृतुः सत्रा महाङ्गधिश्रुतः विश्वे जने धनात्वाः देवास इन्द्रयुयुधुः यदहानक्रमादीरः यद्रोदवाधिकेभ्यश्चक्रम् कुत्साः ययुध्यते उषाय इन्द्रसूर्यम् यत्र देवान् गृहायतो विश्वान् अयुध्यये कयित् त्वमिन्द्रवनूम् गृहन् यत्रोदमर्त्यायकमरीनाजिन्द्रसूर्यम् प्राभस्सचीभिरेतसम् किमादुदासी वृत्रहन्मघवन्मन्युमत्तमः अत्राहतानुमादीरः एतद्भेदुतवीर्या अमिन्द्रचकर्तपौंस्यम् स्त्रियम् यद्दुर्घनायुपम् वधेर्दुहितरम् दिवः दिवश्चिद्घादिहितरम् महानाहीयमानाम् पुरासमिन्द्रसम्पीनके अपोषा अनसस्वरत्सम्पिष्टादः विद्युषीः नियत्सीम् शिश्नथदृशाः एतदस्या अनस्वयेषु सम्पिष्टम् विपास्य ससारसीम् परापताः उदसिन्धम् विबाल्यम् विदस्थानामधिक्षमि वरिष्ठा इन्द्रमाययाः
उत सुष्णस्य धृष्णुया प्रवृक्षो अभिवेदनम् पुरोयदस्य सम्पिनक् उत दासङ्कौलितरम् बृहदः पर्वतादधि अवाहन्निन्दसम्भरम् उत दासस्य वर्चिनः सहस्राणि शतावधीः अधिपञ्च प्रधीन्वीव उदत्यम् पुत्रमग्रुवः परावृत्तम् सदक्रदुः उक्थेष्विन्द्राभजत् उदत्या दुर्गसायतुः अस्मादारासजीपतिः इन्द्रो विद्वान् अपारयत् उदत्या सद्यार्याः सरयोरिन्द्रपारदाः अर्णाचित्ररथावधीः अरद्वाजहितानयोन्धम् श्रोणम् च वृत्रहन् न दत्तेः सुम्नमष्टवे शतमस्मन्मयीनाम् पुरामिन्द्रो व्यास्यत् दिवो दासाय दासुषेः अश्वापयद्दभीताये सहस्रात्रिंशतम् हतैः दासानामिन्द्रो मायया सखे दुदासी वृत्रहन् समान इन्द्रगोपतिः यस्ता विश्वानि चिच्युषे उत नूनम् यदिन्द्रियम् करिष्या इन्द्रपौंस्यम् अज्ञानकिष्टदामीरत् वामम् वामन्त आदुरे देवो दधात्वर्यमा वामम् पूषा वामम् भगो वामम् देवः करूलति कयानश्चित्रा भूवदूते सदा वृधः सखाः कया सतिष्ठया वृता कस्वाः सद्यो मदानाम् हिष्ठो मत्सदन्धसः दृढादिदारुदेवसु अभीषुणः सखीनामभितागऋणाम् शतम् भवास्यूतिभिः अभीनाववृत्स्वचक्रन्न भृत्तमर्वतः नियुद्भिश्चर्षणीनाम् नवताहि कृतो नामाः पदे भगच्छसि अभक्षिसूर्ये सचाः संयत्त इन्द्रमन्यवस्त्रम् चक्राणि दधन्विरे अधत्वे अधसूर्ये उतस्माहित्वा माहुरिन्मघवानम् सजीपते दाहारमवीदीघयुम् उतस्माः सद्यजित्परीसमानाय संवते पुरोचिम् मंहसे वसु नैक्ष्माः ते सदनजनराधोवरन्त आमुराः न चौत्राणि करिष्यतः अस्मान्वन्तु ते शतमस्मान् सहस्रमूतयाः अस्मान् विश्वाः अभिष्टयः अस्मान् इहावृणीष्वसख्याय स्वस्तये महोराजे दिविद्मते अस्मान् अभिद्धि विश्वहेन्द्रराजापरीनसा अस्मान् विश्वाभिरूतिभिः अस्मभ्यन्ताम् अपावृतिव्रजानस्ते भगोमतः नवाभिरिन्द्रोतिभिः अस्माकम् धृष्णुयारथोऽद्युमाम् इन्द्रानवच्युतः गव्यरस्वयुरीयते अस्माकमुत्तमम् कृधिस्रवोः देवेषु सूर्य परिशिष्टम् जामीवोपरि आदून इन्द्रवृत्रहन्नस्माकमर्धमागहि महान्महीभिरूतिभिः भ्रमिश्चिद्घासिदूतु जिलाचित्रचित्रिणीष्वा चित्रम् क्रीणोश्रुतये दभ्रेभिश्चिच्छसीयाम् संहंसिव्राधम् तमोजसा सखीभिर्ये त्वे सचाः भयमिन्द्रत्वे सचाः भयम् त्वाभिनो नुमः अस्माकस्माकिदुलभ सरश्चित्राभिरद्रिवो न भज्याभिरूतिभिः अनादृष्टाभिरागहि भूयामोषत्वावतः सखाय इन्द्रगोमतः युजो वाजाय गृह्वाये
त्वम् ह्येकयीसीष इन्द्रवाजस्य गोपातः स नो यन्धिमहीविषम् न त्वा वरन्ते अन्यथा यद्दित्ससि स्तुतो मघम् यगोरुभ्य इन्द्रगिर्वणः अभित्वा गोतमा गिरानोषधप्रदावने इन्द्रवाजाय विश्वाये हृदेवोचामवीर्या आयामन्दसान आरूजः पुरोदासीरभीत्य ताते गृह्णन्ति वेधसो जानी चकर्थपौंस्या सुतेष्विन्द्रगिर्वणः अरीवृधम् तगोतमायिन्द्रत्वे स्तोमवाहसः ऐषुधा वीरवद्यसाः यच्छिद्दिशस्वतामसीन्द्रसाधारणस्त्वम् तन्वाभयम् गावामहे अर्वाचीनो वसो भवास्मे सुमत्स्वान्धसः सोमानामिन्द्रसोमपाः अस्माकम् तामतीनामा सोम इन्द्र यच्छतु अर्वागावत्तया हरी पुरोलासम् च नोघसो जोषयासे गिरश्चनः वधूयुरिवयोषणाम् सहस्रम् यदीनाम् युक्तानामिन्द्रामीमहे शतम् सोमस्य कार्याः सहस्राते सदा वयङ्गभामाच्छावयामसि अस्मत्राराधयेतु ते दश ते कलसानाम् हिरण्यानामधीमहि भूरिदासि वृत्रहन् भूरिदा भूरिदेहि नो मादभ्रम् भूर्याभर भूरिहेदिन्द्रजित्ससि भूरिदाह्यसि श्रुतः पूरुत्रासूरवृत्रहन् आनो भजस्वराधसि पते बभ्यो विचक्षणसंसामि घोषणो न पात् माभ्याङ्गा अनुशिश्रदः खनीनकेव विद्रधेन वेद्रुपदे अद्भरे बभ्रूयामेषु शोभेते अरम्मवुस्रजाम्ने रमनुस्रजाम्ने बभ्रूयामेष्वसृधाः भद्रम् नो अपि वातयमनाः हरिः प्रभुभ्यो दूतमिव वाचमिष्य उपस्थिरे स्वैतरीम् धेनुमीले देवातदूतास्तरणिभिरेभैः परिज्ञाम् सद्यो अपसो बभूवुः यदा रमक्रन् नृभवः पितृभ्याम् परिविष्टिवेषणादंसनाभिः आदिदेवानामुपसख्यमाजम् धीराः पुष्टिमवहन्मनायै पुनर्ये चक्रुः पितरायुवा नासनायूपे वजरनाशयाना देवाजो विभ्वान् ऋभुरिन्द्रवन्तो मधुत्सरसो नो वन्तु यज्ञम् यत्संवत्स मृभवो गामरक्षन् यत्संवत्स मृभवो वा अभिंसन् यत्संवत्समभरन् भासो अस्यास्ताभिः समीभिरमृतत्वमासुः ज्येष्ठाः तमसाद्वागरे दिगणीयान्द्रेन्द्रेण भामेत्याः अनिष्ठाः चतुरस्करे दिष्टष्टनुभवस्तत्त्वान यद्वचो वः सत्यमो जौन्नरयेवा हि चक्रुरनुस्वधा मृभवो जग्मुवेताम् विभ्राजमानाम् क्षमसाम् अहेवावेन त्वष्टाः चतुरो ददृश्वान् द्वादशद्योन्यदगोह्यस्यादिच्छेरणम् मृभवः ससन्ताः सुक्षेत्रा गृह्णन्ननयन्त सिन्धोन् धन्वा तिष्ठन्नोषधीर्निम्नमापाः रथम् ये चक्रुः सुवृतम् रथेष्ठाम् ये धेनुम् विश्वयुः
सोमम् विश्वरूपाम् करादक्षन् भृभवो रयिन्नस्वसस्वसस्सुहस्ताः अभोक्येषामजूषन्त देवाभिकृत्वामनसादीध्यानाः वाजो देवानाम् सुकर्मेन्द्रश्चर्भुक्षावरुणस्य विद्वाः ये हरिवेदयोक्तावदम् इन्द्राय चक्रस्वयुजाये अस्वाः ते राजस्पोषम् द्रवीणान्यस्मे धत्तर्भवः क्षेमयन्तो न मित्रम् इदान्नः पीतिमुदवो मदम् धर्मऋते श्रान्तस्य सख्याय देवाः ते नूनमस्मे ऋभवो वसूनि तृतीये अस्मिन् सवने दधात प्रभर्विर्भावाजयिन्द्रो नो अच्छेमम् यज्ञम् रत्नधेयोपाजात इदाहिवो धिषणा देव्यन्नामधात्पीतिम् सम्मदा अग्मदावः इदारासो जन्मनो वाजरत्ना उतरतुभिर्भवो मादयध्वम् सम्भो मदा अग्मतसम्परम् धिस्सुवीरामस्मे रजिमेरयध्वम् अयम् वो यज्ञर्भवो कार्यमामनुष्वत्प्रतिवो दधिद्वे प्रवोच्छाजुजुषाणासो अस्तुरभूतविश्वे अग्र्योतवाजाः अभूतवो विधते रत्नदेयमिदानरोधासुषे मत्याय विबलदायार्भवो ददेवो महि तृतीयम् सवनम् वदाय आवाजातोपनर्भुक्षमहो नरो द्रवीणसो गृणानाः आवः पीतयोऽभिपित्ते अह्नामिमाहस्तम् नभस्वरिवग्मन् आनपादस्ववसो यातनोपेमम् यज्ञम् नमसा हूयमानाः सजोषसः सूरयो यस्य कस्तमध्वः पादरत्नधा इन्द्रावन्तः सजोषा इन्द्रवरुणेन सोमम् सजोषाः पाहि गर्वणो मरुद्भिः अग्रेवाभिर्ऋतुपाभिः सजोषाज्ञास्पत्नीभिरत्नदाभिः सजोषाः सजोषसादित्यैर्मादयध्वम् सजोषसर्भवः पर्वतेभिः सजोषसो दैव्येनासवित्रा सजोषसः सिन्धुभिरत्नधेभिः ये अश्विनाये विदराजभूतिहेनुम् दक्षर्भवो ये अश्वाः ये अंसत्राजर्धग्नोदशीले विद्भो नरस्वपत्यानि चक्रुः ये गोमन्तम् वाजमन्तम् सुवीरम् रयिम् धत्तवसुमन्तम् पुरुक्षम् ते अग्रे पार्भवो मन्दसाना अस्मे धत्तये च रातिम् गृह्णन्ति नाभाभूतनवो दीदृशामानिः स्वस्तार्भवो यज्ञे अस्मिन् समिन्द्रेण मदथसमरुद्धिः सम्राजभिरत्नधेयाय देवा